वदामि संस्कृतं संस्कृतं तदा सदा। ध्यायामि संस्कृतं सम्यक् ध्यायामि ध्यायामि संस्कृतं संस्कृतं सम्यक् सम्यक्। वन्दे संस्कृतमातरम्। वन्दे वन्दे संस्कृतमातरम् संस्कृतमातरम्। संस्कृतस्य प्रसाराय संस्कृतस्य संस्कृतस्य प्रसाराय प्रसाराय नैजं सर्वं ददाम्यहम्। नैजं नैजं सर्वं ददाम्यहम् ददाम्यहम्। संस्कृतस्य सदा भक्तो संस्कृतस्य संस्कृतस्य सदा सदा भक्तो भक्त्यो वन्दे संस्कृतमातरम्। वन्दे वन्दे संस्कृतमातरम् संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य संस्कृतस्य कृते कृते जीवन् जीवम्। संस्कृतस्य कृते यजन् संस्कृतस्य संस्कृतस्य कृते कृते यजन् यजम्। आत्मानमाहुतं मन्ये आत्मानमाहुतं आत्मानमाहुतं मन्ये मन्ये। वन्दे संस्कृतमातरम्। वन्दे वन्दे संस्कृतमातरम् संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वन्दे वन्दे संस्कृतमातरम् संस्कृतमातरम्। अस्तु, धन्यवादः। अत्र अस्माकम् एतत्तु प्रप्रथमगोष्ठी अस्ति। मम चिन्तनमस्ति सप्ताहे एकवारं वा सप्ताहद्वये एकवारं वा वयं सर्वे मिलामः। मिलित्वा किञ्चित् कथम् अग्रे वयं गन्तुं शक्नुमः, कथम् इतोपि अधिकं कार्यं कर्तुं शक्नुमः इत्यादि विषयान् स्वीकृत्य चर्चां कुर्मः इति चिन्तनम्। अत्र सर्वे संस्कृतम् अवगच्छन्ति खलु? किमपि कष्टमस्ति वा? न महोदय, संस्कृतमाध्यमे एव वयं सम्भाषणं कुर्मः चेत् क्लेशः किमपि नास्ति महोदय। संस्कृतेन आम्, क्लेशः किमपि नास्ति चेत् अत्र प्रयत्नं कुर्मः। यावत् शक्यं तावत् वयं इतोपि अभ्यासम् आवश्यकं महोदय। अभ्यासं तु अत्र भवति खलु? अत्रैव अस्तु महोदय। सप्ताहे सप्ताहे मिलामः चेत् अवश्यम् अभ्यासं भवति। अस्तु महोदय। कुर्मः। प्रचारविभागस्य संस्कृतभाषायाः आवश्यकता नास्ति। कारणं किम्? अस्माकं प्रचारः तु असंस्कृत इत्युक्ते ये संस्कृतं न जानन्ति तेषां कृते एव अस्माकं प्रचारविभागः कार्यं करोति। अतः आङ्ग्लभाषा सम्यक्तया जानाति वा, तेलुगुभाषा वा, हिन्दीभाषा वा सम्यक् जानाति चेत् पर्याप्तं चेतेव अलम्। किन्तु संस्कृतभारत्याः कार्यकर्ता इत्युक्ते अवश्यं मुखे संस्कृतं भवेत्। अत्र वयम् एवमपि प्रयत्नं कुर्मः, दोषरहित संस्कृत सम्भाषणं कर्तुं प्रयत्नं कुर्मः इति। परस्परं दोषपरिष्कारं कृत्वा वयम् अग्रे गच्छामः। अस्माकं तेलङ्गाणा प्रान्त अध्यक्षवर्यः ब्रह्मश्री नरेन्द्र काप्रे वर्यः अपि प्रविशन्ति। अत्र आगत्य अस्मान् आशीर्वादं ददाति, एवं मार्गदर्शनमपि कुर्वन्ति, कथम् अग्रे सम्यक्तया लाभदायकतया एवमेव संस्कृतभारत्याः एवं संस्कृतभाषायाः
अग्रेषणं कथं कर्तुं शक्नुमः सम्यक्तया इति महोदयेन मार्गदर्शनं वयं प्राप्नुमः। अस्तु, वयं किं कुर्मः? प्रारम्भसमये तु वयम् एवं कुर्मः, अस्माकं प्रान्ते यत्र यत्र वयं निवसामः तत्र किमपि संस्कृतभारत्याः कार्यं प्रचलति चेत् तत्र गत्वा कार्यक्रमस्य विवराणां ग्रहणं, तस्य कार्यक्रमस्य वार्तापत्रिकामध्ये वा नो चेत् यत्र कुत्रापि प्रसारमाध्यमेषु मुद्रणं भवेत्, प्रचारं भवेत्, नो चेत् अस्माकं वेब्सैट् मध्ये अपि अस्माकं बहवः वार्तापत्रिकाः सन्ति वेब्सैट् मध्ये, तत्रापि किञ्चित् किञ्चित् अस्माकं संस्कृतभारत्याः प्रचारं, संस्कृतभारती इति किम् इति बहवः जनाः न जानन्ति इदानीम्। अतः प्रप्रथमं तु एवं कुर्मः। द्वितीयं तु अस्माकं एतत् वाट्सप् समूहः अस्ति, तत्र अहं प्रतिदिनं किमपि विषयम् अधिकृत्य वार्तां प्रेषयिष्यामि। तस्याः अस्माकं अस्माकं मध्ये अस्माकम् अध्यक्षवर्यः नरेन्द्र काप्रेवर्यः आगतवान् आसीत्। महोदयम् आह्वयामि, यथा महोदयः सिद्धः भवति तदा अहम् आह्वयामि, वयं चर्चां कुर्मः। अस्तु, अतः प्रप्रथमतया किं कर्तव्यं? प्रचार। हरि ओम्, आनंद महोदय। महोदय नमस्कारः। भवान् अहं समावेशे उपस्थितो नमो नमः नमो नमः। भवान् मम एकं वाक्यं शृणोतु। अहं समावेशे उपस्थितो भवामि। मम सन्देशम् अर्धघण्टानन्तरं वदामि। अस्तु अस्तु, धन्यवादः महोदय। धन्यवादाः स्मः वयं सर्वे। अस्तु, अत्र प्रप्रथमं तु किं कर्तव्यं? संस्कृतभारती किम् इति ज्ञानं प्राप्तव्यं प्रप्रथमम्। अत्र अहं वदामि, प्रप्रथमस्थानम् अहं प्रेषयिष्यामि च, समूहे स्थापयिष्यामि, कुत्र कुत्र संस्कृतभारत्याः विवराणि वयं प्राप्तुं शक्नुमः इति। अत्र प्रप्रथमं तु संस्कृतभारती.in संस्कृतभारती.in इति अस्माकं वेब्सैट् अस्ति। तत्र संस्कृतभारत्याः विषये सर्वाणि विवराणि प्राप्तुं शक्नुमः। अस्तु, किं किं प्राप्तव्यम् इति प्रश्नः उदेति। किं किं प्रचारसदस्याः कानि कानि विषयानि ज्ञानं प्राप्तव्यम् इति प्रश्नः भवति। संस्कृतभारत्याः प्रचारं कथं करोति इति प्रथमप्रश्नः भवति। कथं प्रचारं करोति इत्युक्ते, अस्माकं तु सम्भाषणाशिबिरमेव प्रप्रथमस्तरः। सम्भाषणाशिबिरमित्युक्ते 10 दिनात्मकं, प्रतिदिनं
घण्टाद्वयपर्यन्तं पाठनं प्रचलति। पाठनस्य भावः भवति सम्भाषणमेव, किमपि नास्ति। अत्र किमपि लेखनं नास्ति। सामान्यतया सम्भाषणशिबिरे गन्तव्यं, तत्र श्रवणं सम्भाषणम् इत्येव। शृणोतु वदतु इत्येव अस्माकं प्रप्रथमसोपानं भवति। अनन्तरं भवति साप्ताहिकमेलनम् इति। सप्ताहे ये जनाः 10 दिन सम्भाषणशिबिरे आगतवन्तः तेषां ज्ञानवृद्ध्यर्थं 10 दिन सम्भाषणशिबिरे तु किं भवति, किञ्चित् सम्भाषणज्ञानं प्राप्नुवन्ति। तदनन्तरम् अग्रे गन्तुं दोषनिवारणं कर्तुं सप्ताहे मिलित्वा चर्चां कुर्वन्ति। कुत्र चर्चां कुर्वन्ति इत्युक्ते बस्ती इति वदामः, जनपदमिति वदामः, तत्र मिलित्वा कश्चन कार्यकर्तारः गृहे उषित्वा चर्चां कुर्वन्ति। तदनन्तरं भवति प्रशिक्षणवर्गः नास्ति। तदनन्तरं 3 दिनात्मक शिक्षणं भवति। तत्र पुनः 10 दिनशिबिरे ये बिन्दुवः अत्र 3 दिनात्मक शिक्षणं भवति, आवासीयं भवति। इत्युक्ते अत्र अस्माकं प्रबोधनवर्गः 7 दिनात्मक आवासीयवर्गः, एतत्तु 3 दिनात्मक आवासीयवर्गः भवति। 10 दिन सम्भाषणशिबिरस्य बिन्दून् स्वीकृत्य किञ्चित् विपुलतया चर्चां कुर्वन्ति। प्रबोधनवर्गः तु भवन्तः सर्वे जानन्ति एव, गतसप्ताहे एव अभवत्। तत्र किं भवति, 10 दिन सम्भाषणशिबिरे यानि न पाठितानि विषयानि सन्ति, इत्युक्ते मध्यमपुरुषः, द्विवचनं सम्भाषणशिबिरे न पाठयन्ति, तेषामपि स्वीकृत्य प्रबोधनवर्गे पाठयन्ति। तदनन्तरं शिक्षकप्रशिक्षणवर्गः भवति। इत्युक्ते 10 दिन सम्भाषणशिबिरविषये टीचर् ट्रेनिङ्ग् इति भवति। तदनन्तरं नैपुण्यवर्गः इति भवति। नैपुण्यवर्गानन्तरं वयं सर्वे सम्यक्तया सम्भाषणं कर्तुं शक्ताः भवामः इति संस्कृतभारत्याः कार्यमस्ति। सम्भाषणशिबिरं तु चलति एव, मार्गं भिन्नमस्ति। अस्तु, समानतया समान्तररूपेण किं चलति, परीक्षाः चलन्ति। संस्कृतभारत्याः 4 परीक्षाः सन्ति। प्रप्रथमं LKG UKG बालानां प्रति अयनम् इत्यादि पुस्तकानि सन्ति, प्रचलति। तदनन्तरं 4th स्टैण्डर्ड् टु 9th स्टैण्डर्ड् शिक्षणं भवति। सरला सुगमा इत्यादि शिक्षणं भवति। तृतीयमस्ति अस्माकं पत्राचारद्वारा संस्कृतम्, इत्युक्ते पोस्टल कोचिंग, प्रवेश परिचय शिक्षा कोविदा इत्यादि। अत्र शिक्षणं न भवति, साक्षात् विद्यार्थी पुस्तकं क्रीणाति, पठति, परीक्षां लेखिष्यति, एवमेव तत्र भवति। तदनन्तरं किं भवति, गीताद्वारा संस्कृतं, संस्कृतं द्वारा गीता इति अपि अस्ति। तदस्ति गीता सोपानं, गीता प्रवेशः इति 4 परीक्षाः भविष्यन्ति। गीता पठनस्य उत्सुकाः जनाः भविष्यन्ति। अहं गीतां सम्यक्तया पठितुम् इच्छामि। तत्र गीतां पठन्तु, किन्तु साक्षात् संस्कृतमाध्यमेन,
पठन्तु इति। तत्र किं भवति? गीता मध्ये लकाराः सन्ति, गीता मध्ये विभक्तयः सन्ति, एकमेकं स्वीकृत्य पाठनं भवति इति संस्कृतभारत्याः विवरणं। तदनन्तरं संस्कृतभारत्याः विभागानि कानि इत्यपि किञ्चित् ज्ञातव्यं भवति। विभागानि कानि संस्कृतभारत्याः? प्रप्रथमं तु शिक्षणविभागः। शिक्षणविभागाभ्यन्तरे किं किं भवति? दशदिनसम्भाषणाशिबिरं वा, नो चेत् प्रवेशवर्ग वा, प्रबोधवर्ग वा, नैपुण्यवर्गः वा, एतानि सर्वाणि तत्रैव। तदनन्तरं पत्राचारविभागः, पत्राचारपरीक्षाणां प्रति पत्राचारविभागः। अनन्तरं पाठशालाविभागः, सरलादि अत्र 4th स्टाण्डर्ड् टु 8th स्टाण्डर्ड् एक्सामिनेशन्स् तेषां प्रति परीक्षाविभागः भवति। तदनन्तरं भवति कलाशालाविभागः इति। कलाशालायामपि संस्कृतं पाठयामः। कलाशाला विद्यार्थिनं प्रति अपि कक्षाः चालयामः इत्यपि अन्यत् अस्ति। अस्तु, एवमेव इति संस्कृतभारत्याः विवराणि। संस्कृतभारती वेब्सैट् मध्ये एतानि सर्वाणि सन्ति। संस्कृतभारत्याः इन्स्टाग्राम् मध्ये अपि स्थानमस्ति, फेस्बुक् मध्ये अपि स्थानमस्ति, एक्स् मध्ये अपि स्थानमस्ति। यत्र कुत्रापि स्थानमस्ति तत्र प्रचारं भवति। प्रचारगणजनाः किं कर्तव्यं? तत्र गत्वा लैक् कर्तव्यं, शेर् कर्तव्यम्। अस्तु, एवं कृत्वा संस्कृतभारत्याः प्रचारं, संस्कृतभारती इति अस्ति इति प्रचारमपि अग्रे अग्रे नेतव्यम्। एतद् अस्माकं प्रचारगणस्य विधानं भवति। अस्तु, तत्र एकः विषयः तु अस्ति। संस्कृतभारती तेलङ्गाणायाः वाट्सप् ఛానల్ अपि अस्ति। तत्र तु अहं स्थापयामि, चिन्ताविषयं नास्ति। भवन्तः सर्वे, भवद्भिः किं कर्तव्यं? स्वस्व फेस्बुक् माध्यमे वा, स्व वाट्सप् समूहानि बहूनि सन्ति। अत्र वाट्सप् ब्राह्मणसमूहमस्ति, वाट्सप् आध्यात्मिकसमूहमस्ति। स्वस्य वाट्सप् माध्यमे ये समूहाः सन्ति तत्र प्रतिदिनं वार्ताप्रसारं कर्तव्यम्। चिन्तयन्तु, अस्माकं 10-दिनशिबिरं चलति। 10-दिनशिबिरं भद्राचलं मध्ये चलति। तत्र सर्वेषां प्रति वार्ताप्रसारम् आवश्यकम्। अतः किं कर्तव्यं? तत्र स्वस्व वाट्सप् समूहानां मध्ये प्रसारं कर्तव्यम् इत्येव। तदनन्तरं लेखनमपि कर्तव्यम्, वार्तालेखनमपि कर्तव्यं भवति। इत्युक्ते यत्र कुत्रापि 10-दिनशिबिरं प्रचलति, आगमिष्यति इति चिन्तयन्तु। आगामिसप्ताहे 10-दिनसम्भाषणाशिबिरस्य आरम्भं भविष्यति। तस्य विषये किमपि वार्ताप्रसारं कर्तुं शक्नुमः वा? अत्र लोकल् वार्तापत्रिका भवति, तत्र किमपि कर्तुं शक्नुमः वा इत्यादि प्रयत्नं कर्तव्यं भवति। अस्तु, एवमेव अहं किञ्चित् वक्तुं
इष्टवान् आगच्छन्तु प्रश्नः अस्ति वा किमपि प्रष्टुम् इच्छन्ति वा कृपया पृच्छन्तु किञ्चित् चर्चां कुर्मः 10 निमेषाभ्यन्तरे अस्माकम् अध्यक्षवर्यः तत्र आगच्छन्ति आगत्य मार्गदर्शनं कुर्वन्ति अत्र बालकेन्द्राः विषये भवान् न वदितवान् उक्तवान् आम् सत्यं बालकेन्द्रस्य विषये अहं किञ्चित् ज्ञातुम् इच्छामि आम् बालकेन्द्रम् अत्र अस्माकं बालकेन्द्रे किं भवति संस्कृतज्ञानं 10 दिनसम्भाषणशिबिरानन्तरं संस्कृतज्ञानं किञ्चित् जनाः प्राप्नुवन्ति तदनन्तरमेव नो चेत् प्रवेशपरीक्षां लेखिष्यन्ति तस्मिन् समये अपि किञ्चित् ज्ञानं प्राप्नुवन्ति तदनन्तरं किं कर्तव्यं स्वगृहे वा देवालये समीपस्थदेवालये वा नो चेत् अत्र किमपि सभाप्राङ्गणम् अस्ति चेत् कम्युनिटी हाल् इति वदामः तत्र वा सप्ताहे सप्ताहे वा शक्यते चेत् प्रतिदिनं वा बालानां प्रति संस्कृत पाठनम् इत्युक्ते किञ्चित् परिचयं कथं परिचयं कुर्मः एतत् बालकेन्द्र शिक्षणमस्ति भवन्तः सर्वे तत्र दृष्टवन्तः प्रायः नागवाणी महोदयं मिलितवन्तः खलु अत्र संस्कृतभारती तेलंगाणायाः प्रान्त बालकेन्द्र प्रमुखा सा किं करोति सा शिक्षणं ददाति बालकेन्द्रं कथं चालनीयम् इति एवमेव एकं पुस्तकमपि अस्ति बालकेन्द्रम् इति पुस्तकमपि अस्ति तत्र किं भवति क्रमशः प्रतिदिनं वा सप्ताहे सप्ताहे वा बालानां शिक्षणं कथं दातव्यम् इति तत्र पुस्तके भवति बालकेन्द्रे सामान्यतया किं भवति प्रप्रथमं तु नियमपालनम् इत्युक्ते डिसिप्लिन् कथं कर्तव्यम् इति कथम् अनुसरणीयम् इति शिक्षणं दातव्यं तदनन्तरं संस्कृत भाषायाः लघु लघु वाक्यानि मम नाम भवतः नाम मम जनकस्य नाम मम जनन्याः नाम इत्यादि लघु लघु वाक्यानि तदनन्तरं पदानां विषये अपि बालकः बालिका वृक्षः मापिका स्थालिका इत्यादि विषयानि तदनन्तरं शारीरिक अंगानां नामानि भोजनसमये भोजनवस्तूनां नामानि मुख्यतया भोजनमन्त्रं प्रातःकाले उत्थानसमये वयं पठामः कराग्रे वसते लक्ष्मी इत्यादि निद्रासमये कस्य श्लोकस्य पठनं कर्तव्यम् एतदपि कथाकथनमपि किञ्चित् उत्साहं तदनन्तरं तत्र मातृवन्दनं तदनन्तरम् अस्माकं जन्मदिन संरम्भमपि जन्मदिनमिदम् इति संस्कृतगीतमस्ति तस्य पाठनम् एवं बहुविध उपायाः सन्ति बालानां कृते आकर्षणजनकं भवेत् बहुविध विषयान् तत्र सन्ति किं कर्तुं शक्नुमः एकवारं यत्र बालकेन्द्रं प्रचलति तत्र गत्वा अपि द्रष्टुं शक्नुमः
कथं चालयन्ति बालकेन्द्रम् इति बालकेन्द्रविषये महोदय। धन्यवादः। कोऽपि प्रश्नः अस्ति वा? अत्र बालकेन्द्रचालनाय अर्हता किमपि नास्ति। मुख्यतया महिलाः सन्ति, महिलाः गृहे तिष्ठन्ति। किञ्चित् अस्माकं प्रचारगणपक्षतः किं कर्तव्यं, किञ्चित् प्रोत्साहनं दातव्यम्। एवं सहायमपि। चिन्तयन्तु, महिला देवालयं गन्तुं न शक्नोति, नो चेत् महिला तत्र गत्वा सम्भाषणं कर्तुं न शक्नोति। तत्र गत्वा वयं किञ्चित् सम्भाषणं कृत्वा तत्र स्थलं सम्प्राप्य मानिटरिङ्ग् इति सप्ताहे सप्ताहे तत्र गत्वा कथं चालयिष्यति, किमपि समस्या अस्ति वा इत्यपि किञ्चित् कर्तव्यम्। बालकेन्द्रस्य विषये न्यूनतम संख्या कथम आवश्यकं, न्यूनतम आयुः परिमिति किं, वयोपरिमिति कति वर्षाणि सन्ति बालकः इति उच्यते। अस्तु, अत्र तु प्रप्रथमं तु कति बालाः आगच्छेयुः इति किमपि संख्या नास्ति। कारणं किं, प्रारम्भसमये तु एकः बालकः वा बालकद्वयं वा आगच्छन्ति। तदनन्तरं वर्ड ऑफ माउथ इति वदामः खलु, गत्वा गत्वा अधिकाः बालाः अपि तत्र प्रविशन्ति, अवश्यं प्रविशन्ति। वयः तु किमपि नास्ति, प्रायः 5 वा 6 वयः इति वयं सीमां स्थापयितुं शक्नुमः। कारणं किं, लघुबालकाः आगमिष्यन्ति चेत् किञ्चित् कष्टं भवति। अतः किञ्चित् 5, 6, 7 वयसि ये बालकाः सन्ति तेषां प्रति प्रवेशं दातुं शक्नुमः। अत्र अस्माकं प्रचारगणपक्षतः किं कर्तव्यं, किञ्चित् प्रोत्साहनं दातव्यं, करोतु इति। एवमेव सरलादि पाठनं विषये अपि वयं किं कर्तुं शक्नुमः, प्रप्रथमं तु कुत्र कुत्र अस्माकं कार्यकर्तारः सन्ति इति प्रप्रथमं ज्ञातव्यम्। चिन्तयन्तु, अहं कोकटपल्ल्यां निवसामि, अत्र कार्यकर्तारः सन्ति वा न सन्ति वा, सन्ति चेत् के, किञ्चित् वार्तालापं कर्तव्यम्। तदनन्तरं तेषां मुखे संस्कृतम् अस्ति वा नास्ति वा, किञ्चिदपि अस्ति चेत्, इत्युक्ते प्रवेशपरिचय उत्तीर्णपरिचयाः सन्ति, इत्युक्ते परिचयपरीक्षाम् उत्तीर्णता प्राप्तवन्तः, अवश्यं ते गत्वा सरल पाठयितुं शक्नुवन्ति। किन्तु समस्या कुत्र आगच्छति, पाठशालां गत्वा तत्र सम्भाषणं कर्तव्यम्। महिला तु सम्भाषणं कर्तुं किञ्चित् लज्जाम् अनुभवति, अरे अहं गन्तुं न शक्नोमि, अहं गत्वा सम्भाषणं कर्तुं न शक्नोमि इति। तत्र अस्माभिः गन्तव्यं, गत्वा किञ्चित् सम्भाषणं कर्तव्यम्। अत्र किमपि सन्देहः पाठशालाजनाः पृच्छन्ति, तत्र किं भवति महोदय, सामान्यतया पाठशाला मध्ये बहुविधविषयानि पाठयन्ति, तत्र संस्कृतमपि अपरविषयमस्ति इति किञ्चित् कन्विन्सिङ्ग् रीत्या वक्तव्यं भवति। तत्र किं भवति, सरल
परीक्षाविषये आवर्षं पाठनं चलति। इत्युक्ते यदा एकेडमिक् इयर् प्रारम्भं भवति, एप्रिल् वा मे वा जून् मासे वा, प्रायः जून् मासे एकेडमिक् इयर् प्रारम्भं भवति। तस्मिन् समये सरला इति पुस्तकं स्वीकृत्य सर्वे क्रीणन्ति। स्वीकृत्य पाठनस्य आरम्भं भवति। पाठनं प्रचलति, आवर्षं पाठनं प्रचलति। यदा पाठशालायाः एन्युवल् एग्जामिनेशन्स् भविष्यति, तस्मिन् समये एव संस्कृतविषये सरलाविषये अपि परीक्षाः सामान्यतया करिष्यन्ति। तदनन्तरं किं भवति? संस्कृतभारती पक्षतः प्रमाणपत्रं दीयते। एषः बालकः सरलापरीक्षायाम् उत्तीर्णः इति। तत्र किं भवति? प्रोत्साहनं भवति। अत्र जनकौ अपि प्रोत्साहनं भवति। ओ सर्टिफिकेट् अस्ति। तदनन्तरं किं भवति? संस्कृतभारत्याः प्रचारं भवति। संस्कृतभारत्याः सर्टिफिकेट् प्रमाणपत्रं खलु। प्रमाणपत्रम् इत्युक्ते सर्टिफिकेट्। संस्कृतभारत्याः प्रमाणपत्रम् अत्र किं भवति? बालकः गृहे स्वीकरिष्यति, तत्र सर्वान् प्रति अपि दर्शयति। सर्वे जानन्ति, और संस्कृतभारती संस्कृतं पाठयति, सर्टिफिकेट् अपि ददाति इति। अस्माकं कार्यं प्रचारगणस्य कार्यं तु एवं भवति। संस्कृतभारती अस्ति, संस्कृतं पाठयति इति अग्रे अग्रे नेतव्यम्। अत्र अन्यदपि कुर्मः। प्रमाणपत्रवितरणसमये किञ्चित् बृहत् कार्यं समापनसमारोहः इति कुर्मः। प्रबोधनवर्गे वयं कृतवन्तः खलु समापनसमारोहः इति। स्मरति वा? क्लोजिंग सेरेमनी इति। एवमेव सरलापरीक्षायाः अनन्तरम् अपि क्लोजिंग सेरेमनी कुर्मः। तत्र किमपि लोकल् लीडर् भवति, नायकः, नो चेत् प्रमुख व्यक्ति भवति, तं तत्र आहूय किञ्चित् कार्यक्रमं, वार्तापत्रिकामपि मुद्रणं भवेत् इति प्रयत्नं कर्तव्यम् इत्येव। अस्माकं कार्यक्रमं तु प्रचारगणस्य कार्यक्रमं तु एवमेव भवति। संस्कृतभारती सर्वे जानेयुः इति। इति सरला परीक्षा महोदय। इति सरला परीक्षा। अतः किं कक्षा तु किं कक्षा पर्यन्तं स्वीकृतं भवति। अस्तु, सरला परीक्षा 5th स्टैंडर्ड ऑनवर्ड्स, पंचम कक्ष्यातः अष्टम नवम कक्षा पर्यन्तं पाठयितुं शक्नुमः। यावत् सौकर्यं, यावत् शक्यं तावत्। अत एव किं भवति? चिन्तयन्तु, 5th क्लास मध्ये आरम्भं भवति, नो चेत् 6th क्लास मध्ये सरलायाः आरम्भः। सरला, सुगमा, सुखदा, सरसा, चतस्रः परीक्षाः सन्ति। इत्युक्ते 6th, 7th, 8th, 9th अभवत्। 10th क्लास तु पब्लिक् परीक्षा भवति। संस्कृत परीक्षा लेखितुं जनाः उत्साहं न दर्शयन्ति। अस्तु, तदनन्तरं यदा बालकः इंटरमीडिएट फर्स्ट इयर प्रविशति, तस्मिन् समये प्रवेशपरीक्षां लेखितुं शक्नोति।
अस्माकं कर्तव्यं भवति सः अवश्यं प्रवेशपरीक्षां लिखेयुः। प्रवेश परिचय शिक्षा कोविद एग्जाम एव्री 6 months भवति। प्रवेश 6 months, परिचय 6 months। फर्स्ट इयर यदा बालकः इंटरमीडिएट फर्स्ट इयर संपन्नं भवति तस्मिन् समये तस्य परिचय अपि संपन्नं भवति। तदनन्तरं शिक्षा कोविद इंटरमीडिएट सेकेंड इयर। इंटरमीडिएट सेकेंड इयर संपन्नं भवति चतस्रः परीक्षाः बालकः लेखितुं शक्नोति इति अस्माकं मनसि स्थापनीयम्। सरला तदनन्तरं चतस्रः परीक्षाः सन्ति, तदनन्तरं प्रवेश परिचय। अत्र चिन्तयन्तु 4th स्टैंडर्ड मध्ये सरलायाः आरम्भं भवति। सः सम्यक्तया वक्तुमपि शक्नुवन्ति संस्कृतमाध्यमे शक्नुवन्ति। by the by they can speak in संस्कृतं। we have भवन्तः पश्यन्तः प्रायः तत्र बालाः आगतवन्तः खलु, ते संस्कृतं वदन्ति चेत् प्रवेश परीक्षा लेखितुं शक्नुवन्ति। किञ्चित् एवमपि कर्तुं शक्नुवन्ति। एवं रीत्या सरलादिपरीक्षाः प्रवेशादिपरीक्षाः अपि कर्तव्यम्। प्रवेशपरीक्षा विषये बहवः जनाः न जानन्ति। प्रवेशपरीक्षा सुलभं भवति, सुलभतया लेखितुं शक्नुवन्ति। संस्कृतभारती कोचिंग अपि उचितरूपेण ददाति। बहवः जनाः न जानन्ति। ते चिन्तयन्ति प्रवेशपरीक्षा इत्युक्ते कष्टं भवति, संस्कृतपरीक्षा भवति इति ते चिन्तयन्ति। तत्रापि किञ्चित् वयं सर्वे गत्वा प्रचारं कर्तव्यम्। महोदय पृच्छन्तु। एकः विद्यालयः अस्ति। विद्यालयः अस्ति। आम्, विद्यालयः अस्ति। तत्र संस्कृतभाषा न पठन्ति, पाठयन्ति। पाठयन्ति। तत्र षड् वर्षतः षड् कक्षातः छात्रां यदि अध्यापकः तत्र प्रधानाध्यापकः इच्छति चेत् वयं शिक्षकः प्रदानं कर्तुं शक्नोति वा? शिक्षकप्रदानं तु कर्तुं न शक्नुमः, किन्तु अत्र समीपे अस्माकं कार्यकर्ता अस्ति चेत् सः गत्वा उचितरूपेण एकवर्षपर्यन्तं पाठयति। तदनन्तरम् अत्र तेलुगु टीचर् वा हिंदी टीचर् वा भवति, तस्य कृते शिक्षणं दद्मः। सरलायाः पाठनं तु सुलभं भवति, ते कर्तुं शक्नुवन्ति। अतः किं भवति, ते इंडिपेंडेंट भवन्ति। एवमपि कर्तुं शक्नुमः। तत्र किं कर्तव्यम्, अत्र कार्यकर्ता मिलति वा इति चेत् धनविषयम् आगच्छति। पाठशाला धनं दातुम् इच्छति चेत् वयं कार्यकर्तारं यत्र कुत्रापि प्राप्तुं शक्नुमः। संस्कृतभारती तेलंगाना ददाति वा प्रोवाइड करोति वा इति चेत् किञ्चित् कष्टमेव, वयमेव कुर्मः, चिन्ता विषयं नास्ति। अस्तु, यदि अहमेव आम् यदि पाठयितुम् इच्छति नित्यं न
सप्ताहे एकवारं वा द्विवारं वा गच्छतु सरला परीक्षा कृते यदि पाठयितुम् इच्छामि हम्म, तत् अहं कर्तुं शक्नोति अवश्यं महोदय, अवश्यम्। अत्र चिन्तयामि। सरला मध्ये किं भवति, सरला पुस्तकं तु लघु पुस्तकमस्ति। तत्र किं भवति, अ आ अक्षराणां ज्ञानं प्रप्रथमं, तदनन्तरं तु लघु लघु वाक्यानां पाठनं भवति, अतिलघु वाक्यानां पाठनं भवति। अनन्तरं भवान् तु सुलभतया पाठयितुं शक्नुवन्ति। तदनन्तरं अत्र पाठनसमये किं भवति, अस्माकं ज्ञानवर्धनमपि भवति। कथं, पाठनसमये वारं वारं वयं वदामः मम नाम, भवतः नाम, भवत्याः नाम इत्यादि, अत्र कुत्र तत्र अन्यत्र सर्वत्र एकत्र, अस्ति नास्ति इत्यादि। अस्माकं कौशलस्य इत्येव अहं चिन्तयामः। उत्तमं महोदय। एकं ग्राममस्ति, शामीर्पेट् समीपे। अस्तु। तत्र एकः प्रभुत्वविद्यालयः अस्ति, एकं निजी विद्यालयः अपि अस्ति। उत्तमं। तत्र द्विकक्षायां स्वीकृत्य सप्ताहे एकदिवसे सरला भाषा संवत्सरपर्यन्तं यदि अहं पाठयामि, तदनन्तरं प्रमाणं पत्रं ददामि चेत् किञ्चित् उत्साहवर्धनं भवति। अवश्यम्। आगामि वर्षे 2 कक्षायां स्वीकर्तुं इच्छां प्रददाति मे प्रधानाध्यापकः अपि किमपि। अवश्यं तत् अहं चिन्तयामि। महोदय, प्रप्रथमं तु आरम्भं करोतु। आरम्भं करोति चेदेव कथं पाठनीयं, समस्याः के भवन्ति इत्यादि विषयान् वयं ज्ञातुं शक्नुमः प्रारम्भं करोति चेत्। अत्र सामान्यतया किं भवति, सप्ताहे एकवारं पाठयति चेत् वरं पर्याप्तं भवति। भवान् कुत्र निवसति? शामीर्पेटे वा? अहं बोलारं प्रान्ते निवसामि। मम अन्य एकः गृहं शामीर्पेटे अस्ति। अस्तु, उत्तमं। सप्ताहे एकवारं वा द्विवारम् अहं गच्छामि, तत्र अहं गच्छामि। अतः चिन्तयामि किञ्चित् तत्र कार्यं कर्तुं किञ्चित् सुलभः, अत्रतः तत्र किञ्चित् सुलभः अहं चिन्तयामि। अस्तु, उत्तमम्। उत्तमं महोदय। अस्माकम् अध्यक्षवर्यः उपस्थितः अस्ति। महोदय, भवान् सिद्धः वा? ओम् ओम्, इदानीम् अहं सिद्धः। अहम् एतावत्पर्यन्तं सर्वं श्रुतवान्, किञ्च बहिः आसम् इति कारणेन सम्मर्दे, किञ्च इदानीं सिद्धः। अस्तु, उच्यता। बहु चलति तत् चलतु, उत्तमं। भवान् बहु सम्यक्तया सर्वं विवरणं वदन् अस्ति। कार्यकर्तॄणां शङ्कासमाधानमपि सम्यक्तया जायमानमस्ति इति महान् सन्तोषः। कृपया अनुवर्तयन्तु, अन्ते अहं वदामि। आम्, अस्तु अस्तु महोदय। आम्, अस्तु। अन्य कोऽपि किमपि प्रश्नः अस्ति वा? कृपया पृच्छन्तु।
रामचंद्रमूर्ति महोदय निवृत्तिः प्राप्तवान् वा? आम् आम्, अग्रे गच्छन्तु महोदय। किमपि सन्देहः, कोऽपि सन्देहः अस्ति चेत् कृपया मां दूरवाणीं कुर्वन्तु, वयम् अवश्यम् अग्रे गच्छामः। अवश्यं नयामः महोदय, चिन्तनं नास्ति। अत्र जून् मासात् आरभ्य नूतन एकेडमिक् इयर् प्रारम्भं भवति, तस्मिन् समये एव कुर्मः, योजयामः। तत् कार्यनिमित्तं प्रथमे किञ्चित् ममतः कोऽपि कार्यकर्ता आगच्छति, यदि आगच्छति तत् कार्यं प्रारम्भं कर्तुं सुलभं भवति इति मम उद्देशः। अस्तु, गच्छामः। कदा गच्छामः? यदा भवान् आगन्तुं शक्नोति वा? अवश्यम् आगमिष्यामि। भवान् कुत्र वसति? अहं तु भवान् कुत्र? कुक्कुटपल्ल्यां वसामि। वसतु। अच्छा, तो किमपि समये भवान् यदि अवकाशं भवेत्, अस्तु, अवश्यं। भवान् यदि समयं ददातु वा, अहं तत्र गत्वा समयं स्वीकरोमि, उपाध्यायतः समयं स्वीकरोमि, अहं परिचयं करोमि। अस्तु भवान् महोदय, एवं करोतु, विद्यालयं गत्वा ते संस्कृतं पाठयितुम् इच्छन्ति वा न वा इति प्रप्रथमं जानातु। तत् विषये अहं किं पूर्वकार्यं कृतवान्। कृतवान्। ते सर्वे जनाः इच्छां प्रकटितः। उत्तमम्। एवं चेत् आगमिष्यामि महोदय। आगत्य अत्र अस्माकं पुनरेव एकवारम् अहं गत्वा विवरणं ददामि। ते विवरणं ददामि। तत्र अहं ते अनुमितमपि प्राप्नोमि। अतः अहं तत्पश्चात् अहं भवान् सूचयन्तु, निमन्त्रणं करोमि। अवश्यम्। अस्माकं प्रान्तप्रमुखः अस्ति राजीव गज्रे इति। राजीव गज्रे, अहं जानाति वा? वर्गे आगतवान् वा? वर्गे आगतवान् वा? न आगतवान् प्रायः। अस्तु, चिन्ताविषयं नास्ति। गार्गे उत्तरप्रदेशतः। न महोदय, राजीव गज्रे इति, सः आगमिष्यति। सः आगमिष्यति। सः प्रमुखः, तेलंगाणा प्रमुखः। सः आगमिष्यति। शक्यते चेत् अहमपि अवश्यम् आगमिष्यामि। गत्वा तत्र मिलामः, चिन्ताविषयं नास्ति। राजीव गज्रे महोदयस्य प्रति अहं वार्तालापं करिष्यामि, चिन्ता मा करोतु। अस्तु, अहं सूचयिष्यामि महोदय। विद्यालयः तु सिद्धः अस्ति। अहं वार्तालापं करिष्यामि, कृत्वा अग्रे सूचयामि, भवन्तं प्रति वार्तां प्रेषयिष्यामि। उत्तमविषयः। उत्तमं महोदय। गोपालकृष्णमहोदयः अस्ति खलु अत्र उपस्थितः? गोपालकृष्णवर्यः। अनन्तकुमार महोदय। चन्द्रकला भगिनी किमपि वक्तुम् इच्छति वा? कृपया वदतु। हरि ओम्। अत्र कोऽपि चन्द्रकला भगिनी? जानकी महोदय। महोदय नमस्कारः महोदय। नमस्कारः। अहमपि बालकेन्द्रं चालयितुम् इच्छामि, कृपया वदतु। किन्तु मम दौहित्रः एककक्षायां गच्छति इदानीम्। एकवारं संस्कृतभारत्याः कार्यकर्तारः आगच्छति चेत् प्रांशुपालकः अस्ति, एतत् संस्कृतम् इति किमपि
इच्छति चेत् इच्छति वा न वा एकवारं वदामः। किमपि श्रूयते वा? आं श्रूयते महोदय। हा, वदतु वदतु, कृपया वदतु। एकवारम् आगच्छेत् संस्कृतभारती कार्यकर्तारः चेत् एतत् संस्कृतभारती उत्तमश्लोकाः इति अहं पाठयामि इति चेत् सम्यक् अस्ति, अहं मम चिन्तना अस्मि। न जानकी महोदये, आमां भवती बालकेन्द्रं चालयितुम् इच्छति, आमां महोदय। नो चेत् विद्यालये पाठयितुम् इच्छति वा? बालकेन्द्रं चालयितुं अधिकवयसः अस्ति महोदय मम समीपे कलाशाला, किन्तु मम दौहित्रः पाठशाला चेत् एतत् मातामहः अस्ति इति समीपम् अस्ति खलु महोदय, तदेव। न, भवती बालकेन्द्रं चालयितुम् इच्छति वा? पाठशाला महोदय। पाठशालायां सरला पाठयितुम् इच्छति। आं महोदय। भवती कुत्र अस्तु, निवसति उत्तमम् महोदय? उत्तमम्। वारस्यगुड प्रान्ते महोदय, वारस्यगुड पद्मनाभ नगर समीपे। अस्तु, एवं करोतु, एकवारं विद्यालयं गच्छतु, अस्तु महोदय। तत्र सूचयन्तु, अस्तु। एवम् अहम् आगत्य, अहमित्युक्ते भवती, आं महोदय। अहम् आगत्य संस्कृतम् उचितरूपेण पाठयितुम् इच्छामि, आं महोदय। संस्कृतभारती पक्षतः। अत्र वयं वदामः अहं पाठयामि इति, किमपि वाल्यू न भवति। संस्कृतभारती पक्षतः इति वदामः चेत् अस्तु संस्था अस्ति इति चिन्तयन्ति। किञ्चित् महोदय, तदेव अहं वदामि महोदय। एकवारं पृच्छन्तु, आम्। विद्यालयः सिद्धः अस्ति चेत् अहम् आगमिष्यामि तत्र। किन्तु अहम् आगमिष्यामि, तदनन्तरं विद्यालयः वदति न, तदनन्तरं आगमनं वृथा भवति खलु। आं महोदय, प्रथमम् अहं वदामि, अनन्तरं भवान् आगच्छतु। आं, सूचयन्तु। अत्र त्वरया कर्तव्यं, कारणं किं, जून् मासात् आरभ्य तदेव नूतन अकाडेमिक् इयर् प्रारम्भं भवति। आमाम्। तत्पूर्वमेव तत्र गत्वा वार्तालापं कर्तव्यम्। अस्तु महोदय। गच्छन्तु, गत्वा वार्तालापं गत्वा वार्तालापं कुर्वन्तु। तदनन्तरम् अवश्यम् अहम् आगमिष्यामि, चिन्ताविषयं नास्ति। इदानीं चत्वारि परीक्षा, सरला, सुगमा, सुखदा, सरसा। इदानीं चेत् ज्ञानं कुत्र अहं प्राप्नुं शक्नोमि? पाठनविषये वा? पुस्तकविषये, पाठनविषये? पुस्तकविषये तु पुस्तकं तु अस्माकं कार्यालयतः भवान् प्राप्तुं शक्नुवन्ति। अस्तु, कार्यालयस्य कृते एकवारं दूरवाणीं करोतु, पोस्ट मध्ये प्रेषयिष्यन्ति। एकं निमेषम्। हरि ओम् महोदय। अत्र पश्यन्तु, एतदस्ति सरला पुस्तकं, सामान्य पुस्तकं, लघुपुस्तकम् अस्ति। तत्र किं भवति, एवमेव भवति। अत्र प्रार्थनाश्लोकं, तदनन्तरम् अस्माकं पश्यन्तु, एवमेव पाठनीयं, कष्टं नास्ति। बृहत् वाक्यानि अपि नास्ति। तदनन्तरम् अत्र मध्ये किं भवति, लघु कथाः अपि भविष्यन्ति।
अत्र पश्यन्तु एवमेव एतत् प्रथमपुस्तकम् अनन्तरं सुगमा इति सुगमा अनन्तरं सरसा अनन्तरं सुखः एवमेव कष्टं नास्ति महोदय यदि प्रयत्नं कुर्वन्ति 4 पुस्तकानि एकवर्षे समाप्तं कर्तुं शक्नोति अस्ति इति मम शक्नुमः किन्तु न किन्तु न भारतः खलु महोदय। हरि ओम्। महोदय अस्तु, गोपालकृष्णवर्यः अस्ति खलु समावेशे? गोपालकृष्णवर्यः अस्ति वा? नास्ति महोदय। अस्तु अस्तु क्षम्यतां महोदय, अहं वक्तुमिच्छामि एकवारं। वदतु वदतु वदतु। चन्द्रकला महोदय। महोदय वदतु वदतु, कृपया वदतु। हस्तमाधः करोतु, अहमपि महोदय, अहमपि बेज्जङ्कि ग्रामे जनेन सह भाषणं करिष्यामि नास्ति कृतवती हाल् अपि रेडि सिद्धः अस्ति, बालकः अपि सिद्धमस्ति, 10 बालकः सिद्धः अस्ति। तेन उक्तवान् यत् प्रमाणपत्रं ददाति वा, एतत् प्रमाणपत्रं ददाति चेत् इण्ट्रेस्ट् भवति खलु। प्रमाणपत्रं बालकेन्द्रस्य विषये वा? बालकेन्द्रे प्रमाणपत्रं न भवति वा? परीक्षानन्तरमेव यत्र परीक्षा बालकेन्द्र अनन्तरं महोदय, बालकेन्द्रे शिक्षणानन्तरं कस्य दिनपर्यन्तं शिक्षणं भवति महोदय? महोदय, एकं विषयं जानातु, यत्र परीक्षा भवति तत्र प्रमाणपत्रं दीयते। बालकेन्द्रे परीक्षा न भवति, 10 दिन संभाषणा शिबिरे अपि परीक्षा न भवति, अत्र प्रमाणपत्रं न दीयते। अच्छा, यदि इण्ट्रेस्ट् वर्धति चेत् अयनं सारणी लिखितुं शक्यते। अयनं सारणी लेखितुं शक्नुवन्ति, किन्तु तत्रापि प्रायः प्रमाणपत्रं न दीयते। दीयते महोदय, बेज्जङ्कि ग्रामे ददाति, प्रमाणं भवत्। सरलादि परीक्षाणां विषये प्रमाणपत्रं दीयते। अयनमपि दीयते वा? अहं न जानामि। उत्तमं, दीयते। प्रमाणं सारणी अयनमपि प्राप्तवन्तः छात्राः। महोदय धन्यवादः। अस्तु अस्तु अस्तु, धन्यवादः। गोपालकृष्णवर्यः पुनः प्रवेशं कृतवान्। हरि ओम्। गोपालकृष्ण महोदय। महोदय नमस्कारः। महोदय सर्वेभ्यः नमस्कारः। कृपया दृश्यताम्। तथा सम्यक् नास्ति मुखम्। उच्यतां समाधीयतां च। सम्यगेव, सम्यक् चलति। महोदय यथा उक्तवान्, यत्र परीक्षा तत्रैव सर्टिफिकेट् भवति, बालकेन्द्रे परीक्षा नास्ति। अनन्तरम् अयनं सारिणी इत्यत्रापि अस्माकं परीक्षा नास्ति। अयनं सारिणी, प्रपद्य इत्यादि इत्यादि पुस्तकानि केवलं स्कूल् मध्ये क्लास् निमित्तमेव। यः कोऽपि स्कूल् मध्ये एकं शिक्षकं स्थापयित्वा वेतनं दत्त्वा पाठयितुम् इच्छन्ति, तेषां कृते एकं सिलेबस्
न श्रूयते महोदय, गोपालकृष्ण महोदय। अस्माकं नास्ति, केवलं सरला परीक्षा एव। केचन इतः पूर्वमपि श्रूयते खलु? तं श्रूयते खलु? आम् आम् आम्, श्रूयते खलु? इदानीं श्रूयते महोदय। तदेव अयनं सारिणी इत्यत्र अस्माकं द्वारा परीक्षा नास्ति। अयनं सारिणी इत्यादिकं केवलं सिलेबस् पुस्तकानि एव। सरला इत्यत्र एव अस्माकं परीक्षा भवति। सरला इत्यस्य अयनम् इत्यस्य भेदः कः इत्युक्ते, सरला केवलम् एकघण्टा निमित्तमेव अस्माकं द्वारा नियमितव्यक्तिः गत्वा पाठयित्वा आगच्छति। परन्तु अयनम् इत्यादिकं तेषां सिलेबस्, तेषां शिक्षकः भवति, तेषां विद्यालयस्य शिक्षकः पृथक् भवति। तेषां शिक्षकस्य आवश्यकता अस्ति, वयम् अस्माकं कार्यकर्ता कोऽपि अस्ति दातुं शक्नुमः, परन्तु वेतनं दातव्यं, मासिकवेतनं भवति। अस्माकं सरला चेत् वयं निःशुल्कं पाठयितुं शक्नुमः, यः कोऽपि विद्यालयः किञ्चित् दातुं शक्नोति तदपि शिक्षकः प्राप्तुं शक्नोति, तावदेव। एकघण्टा निमित्तमेव गत्वा आगच्छति तदा। गोपालकृष्ण महोदय, परीक्षासु मम भेदः। नमस्कारं महोदय। मम एकः प्रश्नः। महोदय, यदि अहं किमपि विद्यालयं सरला पाठनम् इच्छामि, अहं कर्तुं शक्नोमि वा न? शक्नोति, भवान् पाठयितुं शक्नोति, तत्र निषेधः नास्ति। परन्तु भवान् ज्येष्ठः अस्ति, बालाः सन्ति, बालानां कृते भवतां पाठयितुं किमस्ति, सामर्थ्यं तु अस्ति, परन्तु क्षमता, सहना भवेत्। यतोहि बालाः बहु कोलाहलं कुर्वन्ति, मातॄणां कृते सहनशक्तिः अधिका भवति इति चिन्तनम्। अतः मातरः सम्यक् पाठयन्ति इति एकं चिन्तनं। बालाः कोलाहलं कुर्वन्ति चेत् कष्टम्। अतः अतः तत् अहं शक्नोमि। भवतः सहनशक्तिः अस्ति इत्युक्ते भवान् पाठयति, चिन्ता नास्ति। बालाः कोलाहलं कुर्वन्ति, नियन्त्रणं कर्तुं कष्टं। तत् सप्ताहे एकवारं सम्यक् वा? एकवारं एककक्षा, सप्ताहेन एककक्षा। सरला कृते एकदिनम् एककक्षा, सुगमा कृते एककक्षा, एवम्। आरम्भे तु सरला कृते एककक्षा, अनन्तरवर्षे नेक्स्ट् अन्य क्लास् अपि भवति, अतः द्वयं भवितुमर्हति, कक्षा घण्टाद्वयं। प्रारम्भे एकघण्टा पर्याप्तमस्ति। आमां, सरला बहुशः स्कूल् मध्ये 45 मिनिट्स् भवति, 45 मिनिट्स् भवति, 45 मिनिट्स् सरलां पाठयामः। अग्रिमवर्षे ते नेक्स्ट् क्लास् मध्ये नेक्स्ट् सुगमा आगच्छन्ति, नूतनकक्षा सरला पुनः भवति, एवम्। रामचन्द्रमूर्ति महोदय, एकं विषयं तु ज्ञातव्यम्। अत्र कति बालाः सन्ति इति अपि मुख्यविषयमस्ति। चिन्तयन्तु, अत्र शताधिकबालाः सन्ति। तस्मिन् समये तु कक्षाद्वयं वा कक्षात्रयं वा आवश्यकं भवति। इत्युक्ते एकस्मिन् दिने एव कक्षात्रयं स्वीकृत्य सम्पन्नं कर्तुं शक्नोति। नो चेत् दिनत्रयं गन्तव्यं वा इति पाठशालायां प्रति सम्भाषणं कृत्वा निश्चयं स्वीकरणीयं भवति। अवगतं वा? अवगतम्। इदानीं समये कक्षे 30 अधिकं न अस्ति भवति, इदं मम विचारः।
एवं हाँ? चेत् सप्ताहे एकवारं पर्याप्तम्। हाँ, ओके। अहं पूर्ण विवरणं प्राप्य अहं भवतः सह दूरवाण्ये भाषणं करोमि। अस्तु महोदय, अवश्यम्। अस्तु, अन्य कोऽपि वक्तुम् इच्छन्ति वा? प्रश्नः अस्ति वा? जानकी महोदय, भवती अनन्तरं दूरवाणीं करोतु। पाठशालां गत्वा अनन्तरं दूरवाणीं करोतु। अस्तु महोदय, हाँ, निश्चयेन अहं हाँ। चरवाणि करिष्यामि। आम् महोदय, हरि ओम् महोदय। महोदय वदतु। अस्माकं तु उत्तमम् उत्तमम् उत्तमम्। महान् सन्तोषः। प्रौढाः ज्येष्ठाः श्रद्धया अत्र संस्कृतभारतीकार्ये, तत्रापि विशिष्य प्रचारकार्ये प्रचारगणसदस्यरूपेण खलु सर्वे प्रचारगणसदस्यरूपेण चिन्तनं कुर्वन्ति कार्यविषये इति उत्तमः अंशः। एतावत्पर्यन्तम् आनन्दमहोदयः बहु सुलभ सरल भाषणेन कार्यस्वरूपं कार्यपद्धतिं सूचितवान्, दर्शितवान्। अस्माकं मनस्सु ये सन्देहाः तेषां निवारणम् उपायचिन्तनमपि कृतवान्। तत्र अस्माकं ज्येष्ठः गोपालकृष्णवर्यः सोऽपि सम्यक्तया मार्गदर्शनं कृतवान्। आरम्भे तु सर्वेषाम् अभिनन्दनानि, यतोहि संस्कृतकार्यार्थं समयं दातुं कार्यं कर्तुं भवन्तः सर्वे सिद्धाः सन्ति, श्रद्धालवः सन्ति इति अत्यन्तम् अभ्युदयस्य सूचकम् अस्ति। भवादृशानां ज्येष्ठानां प्रचारगणसदस्यत्वेन कार्यं कर्तुं यः सङ्कल्पः, सः सङ्कल्पः अवश्यं सफलो भविष्यति। तेन च ग्रामे ग्रामे जनपदेषु प्रान्ते नगरेषु संस्कृतकार्यस्य अभिवृद्धिः, नूतनानां संस्कृतकार्यं प्रति आनयनं, संस्कृतशिक्षणस्य विषये जागरणम्, एतत् सर्वम् अस्माभिः साधनीयम्। बालकेन्द्रविषये सुदीर्घा चर्चा सम्पन्ना, सरला इत्यादि पाठविषये अपि उत्तमा चर्चा आसीत्। तत्र प्रमाणपत्रविषये प्रश्नः आसीत्।
प्रमाणपत्रं न दीयते इति संस्कृतभारती नियमरूपेण वयं ज्ञातवन्तः। तत्र अहमेव सूचयामि, जनाः इच्छन्ति पत्रम्, एकं सुन्दरं पत्रं भवेत्। वयं प्रमाणपत्रम् इति अस्तु नास्ति, अभिनन्दनपत्रं, प्रशंसापत्रं दातुं शक्नुमः। अतः न कुर्मः इत्यपेक्षया कथं कुर्मः, किं कुर्मः, एकः अंशः एषः। द्वितीयः अंशः, बालकेन्द्रमपि कुत्रचित् देवालये चलति, कुत्रचित् जनसमूहे नाम कम्युनिटी समूहे चलति। ते जनाः यदि प्रमाणपत्रं दास्यन्ति तर्हि अस्माकं का विप्रतिपत्तिः? एते बालकाः अस्माकं देवालये सप्ताहे एकवारम् आगच्छन्ति। अत्र संस्कृतभारती शिक्षकाः बालकेन्द्रं चालयन्ति, पाठयन्ति। एते बालकाः उत्तमान् संस्कारान् अत्र प्राप्नुवन्ति इति कृत्वा एषः बालः संस्कृते श्लोकान् पठति, वाक्यानि वदति। एषः बालः संस्कृतभारती द्वारा संस्कारसम्पन्नः। एवं यदि ते दास्यन्ति सत्यं तर्हि किम्? ये इच्छन्ति प्रमाणपत्रं नाम बालकानां मातापितरौ, ते तु एवं प्रकारेण अपि तृप्ताः भवन्ति, बालकाः अपि तृप्ताः भवन्ति। भवान् एव उक्तवान् प्रमाणपत्रं नाम किमपि पत्रमस्ति चेत् जनाः आगच्छन्ति, गृहे पश्यन्ति, बालकः अपि उत्साहेन स्वमित्रेभ्यः दर्शयति, तेन मित्राणि अपि उत्साहं कुर्वन्ति। तेन केन्द्रे बालकानां संख्या अपि वर्धते, केन्द्राणामपि संख्या वर्धते। एवं प्रकारेण अस्माभिः नास्ति नास्ति इति कथनं न कर्तव्यम्। अस्ति तस्य स्वरूपं वयं चिन्तयामः। अस्माकं हस्ते समयः अस्ति, यथा समयं यथा योग्यं नियमभङ्गः न भवेत्, कस्यापि क्लेशः न भवेत्, जनानाम् उत्साहवर्धनं भवेत्। का हानिः, को दोषः? अस्तु, एवं प्रकारेण एतावत्पर्यन्तं श्रुतांशानां विषये मम अभिप्रायम् अहम् उक्तवान्। सर्वेभ्यः मम एकं निवेदनं, प्रचारगणसदस्याः वयम् इति कृत्वा अस्माकम् उपरि अत्यन्तं किं भवति, जनानां सम्मुखे वयं गच्छामः, अस्मद्द्वारा जनाः संस्कृतभारतीं जानन्ति, संस्कृतभारती कार्यं जानन्ति, संस्कृतभाषां जानन्ति। अतः अस्माकं भाषणम्, अस्माकं व्यवहारः, अस्माकं सम्पर्काः अत्यन्तम् उत्तमाः भवेयुः। तत्र संस्कृतभाषायाः यानि अनेकानि उत्तमानि वैशिष्ट्यानि सन्ति, तेषु एकं प्रधानं वैशिष्ट्यम् अत्यन्तं दृढं समग्रं व्याकरणम् अस्ति। वयं जानीमः तत्र व्याकरणस्य यानि प्रयोजनानि तत्र
तद्विषये महर्षिः पतञ्जलिः यः महाभाष्य प्रणेता मुनित्रयम् इति वयं वदामः। वाक्यकारं वररुचिं, भाष्यकारं पतञ्जलिं, पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्, मुनित्रयं नमस्कृत्य इत्यादि प्रसिद्धमस्ति। तत्र महर्षिः पतञ्जलिः व्याकरण प्रयोजन कथन संदर्भे रक्षोहागम लघ्व संदेहार्थं व्याकरणम् इति प्रयोजनानि दर्शयति। तत्र लघुता साधनम्, असंदेह कथनम्, एतत् प्रयोजनद्वयम् अपि व्याकरणस्य अस्ति। व्याकरणस्य अस्ति इत्यस्य तात्पर्यं संस्कृतभाषायाः अस्ति। तत्र लघुता नाम अल्पशब्दैः अत्यन्तं सुस्पष्टः बोधः, अर्थः, सन्देशः व्यक्तो भवेत्। तच्च संस्कृतभाषया अत्यन्तं श्रेष्ठतया भवति इति विश्वस्तरे सर्वे अंगीकुर्वन्ति। तद् यत् संस्कृतस्य वैशिष्ट्यमस्ति तत् प्रचारकगणसदस्यत्वेन अस्माकं मुखे, अस्माकं लेखने, अस्माकं भाषणे आवश्यकम्। सुस्पष्टं वाक्यं भवेत्, विचारपूर्वकं भवेत्, द्वित्रिपदानि किंच स्पष्टबोधकानि तथा वाक्यं भवेत्। एवं अर्धमात्रा लाघवेन गौरवं मन्यन्ते वैयाकरणाः इति प्रसिद्धि। स्वाध्याय रूपेण वयं सर्वे स्वभाषा स्पष्टता विषये, निर्दुष्टता विषये, सुलभता विषये प्रयत्नः विधेयः, अभ्यासः कर्तव्यः। बहूनि पदानि, बहून् शब्दान् वयं जानीमः, किंच प्रयोग समये विस्मरामः, क्लेशम् अनुभवामः। पूर्वं क्लेशाः भवन्ति स्म अभ्यासार्थम्। इदानीं संगणकद्वारा बहूनि उपकरणानि सन्ति, उत्तमानि उपकरणानि सन्ति। शब्दरूपाणां विषये, धातुरूपाणां विषये, अत्र कः लकारः, कः पुरुषः, किं वचनं, सन्देहो भवति। शब्दस्य विषये अपि एषः शब्दः पुल्लिङ्गे अस्ति वा, स्त्रीलिङ्गे अस्ति वा, इकारान्तः वा, उकारान्तः वा, अस्य तृतीया बहुवचनं किं भवति, अस्य पंचमी एकवचनं किं भवति, अस्य सप्तमी द्विवचनं किं भवति इति वयं क्लेशम् अनुभवामः। ईदृशानां क्लेशानां निवारणाय नित्यम् अभ्यासः कर्तव्यः। विभक्ति योजने बहुधा
प्रमादः भवति। यत्र द्वितीया वक्तव्या तत्र प्रथमां वदामः, यत्र प्रथमा आवश्यकी तत्र द्वितीया भवति अथवा षष्ठी भवति। सः विवेकः अस्माकं जागृतः भवति। यतोहि प्रचारकगणसदस्यत्वेन वयम् अग्रे भवामः। अस्मद्द्वारा जनाः संस्कृते आगच्छन्ति, उत्सुकाः भवन्ति। अतः सुलभानि वाक्यानि, सरल प्रयोगाः, सुष्ठु निर्दुष्ट प्रयोगाः, तत्र अस्माभिः श्रमः विधेयः। अष्टाध्यायी.com इति अस्ति, प्रायः सर्वे जानन्ति। यदि न जानन्ति कृपया एकवारं पश्यन्तु। शब्दरूपाणां धातुरूपाणां विषये बहु उत्तमरीत्या वयं ततः ज्ञातुं शक्नुमः। एवमेव अस्माकं संस्कृतभारत्याः एव अनेकानि पुस्तकानि सन्ति। ज्येष्ठः अस्माकं ऋषितुल्यः अस्ति श्रीमान् जनार्दन हेगड़े महोदयः, यः सम्भाषणसन्देशपत्रिका प्रारम्भकालतः सम्पादकः। शताधिकानि पुस्तकानि लिखितवान्। भाषाशुद्धिविषये, वाक्यप्रयोगविषये महोदयस्य उत्तमोत्तमानि पुस्तकानि सन्ति। विश्वासमहोदयस्य उत्तमानि व्याख्यानानि सन्ति, पाठाः सन्ति। येषां पठनेन श्रवणेन अस्माकं भाषा निर्दुष्टा भवेत्, प्रामाणिकी भवेत्, सुलभा भवेत्, सूत्ररूपा भवेत्, स्पष्टार्थबोधिका भवेत्। तथा अस्माभिः प्रयासः विधेयः। प्रचारकगणसदस्यत्वेन बालकेन्द्रस्य विषये, सरला विषये, सारणी इत्यादि विषये चिन्तनं जातम् उत्तमम्। अस्माकम् अन्ये अपि आयामाः सन्ति। प्रचारकगणद्वारा सर्वेषाम् अपि आयामानां प्रचारः अस्माभिः विधेयः। एकस्य एव अथवा द्वयस्य वा प्रचारः इति नास्ति। संस्कृतभारती प्रचारकः यः प्रचारं करोति सः प्रचारकः। प्रकृष्टेन चरणं चरति इति प्रचारः। नाम निरन्तरं प्रवासः अपि अस्माकं एकं मुख्यं कार्यं भवेत्। प्रतिसप्ताहं यस्मिन् जनपदे वयं वसामः तस्मिन् जनपदे मासस्य प्रथमसप्ताहे एकं नगरं गच्छामः, पूर्वतननगरं गच्छामः। द्वितीयसप्ताहे दक्षिणस्यां दिशि नगरं गच्छामः। तृतीयसप्ताहे पश्चिमस्यां दिशि यत् नगरमस्ति तत्र गच्छामः। चतुर्थसप्ताहे उत्तरस्यां दिशि एकस्मिन् नगरे प्रचारार्थं गच्छामः। एवं प्रकारेण यत्र यत्र जनसम्मर्दः भवति, यत्र यत्र जनाः उपविशन्ति, समयभेदेन, स्थानभेदेन
उपवेशनानि अपि भिन्नानि भवन्ति। कानिचन स्थानानि भवन्ति यत्र महिलाः अधिकतया उपविशन्ति, कानिचन स्थानानि भवन्ति यत्र वृद्धाः अधिकतया उपविशन्ति, कानिचन स्थानानि भवन्ति यत्र बालकाः युवकाः अधिकतया भवन्ति। तत्सर्वम् अस्माभिः विचिन्त्य बालकैः सह यत्र मेलनं तत्र तेषाम् आकर्षणार्थं यद् आवश्यकं तदस्माभिः तत्र प्रस्तोतव्यम्। यत्र महिलाः उपविशन्ति तत्र किं वक्तव्यं विचारं कृत्वा तत्र गन्तव्यम्। यत्र वृद्धाः, एवं प्रकारेण सर्वत्र एका एव रीतिः भवेत् इति नास्ति। यतोहि गणशः जनाः उपविशन्ति, अतः तस्य गणस्य कृते कथम् अस्माकं कार्यस्य निवेदनं भवति चेत् ते आकृष्टाः भवन्ति, प्रेरिताः भवन्ति, कार्येण सह संलग्नाः भवन्ति इति विचिन्त्य यदि वयं चलामः अवश्यम् अस्माकं कार्यं लाभदायकं भवति, आनन्ददायकं भवति। अस्माकमपि समयः सफलो जातः। मम संस्कृतसेवा, मम संस्कृतमातुः उपासनं सम्यक् जातम् इति अस्माकं तृप्तिः भवति, सन्तोषः भवति। सा संस्कृतमाता अपि, यां वयं प्रतिनित्यं वदामः वन्दे संस्कृतमातरं, सा अपि प्रसीदति, अनुगृह्णाति। अतः वयं सर्वे श्रद्धया अस्माकं कार्यस्य भागद्वयम्, एकः भागः स्वस्य भाषा स्तराभिवृद्धिः, तत्र शुद्धिः, लिङ्गानां विचारः, विभक्तीनां विचारः, रूपाणां विचारः कर्तव्यः। लेखने शुद्धता, अस्माकं स्वाध्यायः, प्रचारे लेखनकार्यद्वारा प्रचारः अपि भवति। अस्माकं मित्राणां ये समूहाः भवन्ति तत्र प्रतिनित्यम् एकं वाक्यं वा एकं सुभाषितं वा वयं लिखामः, मुखेन वदामः। तदस्माकं लेखनं शुद्धं भवेत्, निर्दुष्टं भवेत्, प्रामाणिकं भवेत्। पुनः तस्य वाचनं नाम श्लोकस्य गानमपि अत्यन्तं मधुरं, सरलं, सुस्पष्टं भवेत्। तेन जनाः सन्तोषम् अनुभवन्ति। द्वितीय भागे प्रचारः नाम बहिः सञ्चरणं, जनानां संपर्कः, जनसंपर्कः अपि गणशः, बालकगणः, युवकानां गणः, मातापित्रोर्गणः, वृद्धानां गणः, प्रौढानां गणः, तैः सह मित्रता साधनीया। तेषां चिन्तनं कथमस्ति, तेषाम् आकाङ्क्षाः कथं सन्ति इति विज्ञाय तदनुसारेण अस्माभिः तत्र पदक्षेपः करणीयः।
अस्तु, यदि भवन्तः सर्वे एवं वाञ्छन्ति तर्हि मम समीपे कश्चन उपायः अस्ति। वदामि वा? इति अस्माभिः प्रश्नः कर्तव्यः। यदा ते अभिमुखाः भवन्ति तदा अस्माभिः प्रचारकरूपेण तेषां कृते यद् योग्यं तत् सूचनीयम्। तत्र अस्माकं क्रमः अस्ति। 10 दिन संभाषण शिबिरे सर्वेषां प्रवेशः भवेत्। ते तत्र आगच्छेयुः। एवं प्रकारेण अस्माकं यानि यानि कार्याणि सन्ति तेषां कार्याणाम् अस्माकं परितः सर्वासु दिक्षु सञ्चरणेन आदौ अस्माकं शरीरप्रचारः, अनन्तरम् अस्माकं वाक्प्रचारः, अनन्तरम् अस्माकं सिद्धान्तप्रचारः, अनन्तरम् अस्माकं कार्यप्रचारः। एवं प्रकारेण यदि वयं साधयामः अवश्यं उत्तमं भवति। एवमेव अस्माकं मेलनानि, यथा अद्य मेलनं सम्पन्नम्, एवमेव नियमिततया निर्धारणं कृत्वा मासे एकवारं वा पक्षे एकवारं वा समयः कः इत्यादिकं निर्णीय अद्य प्रथममेलनमिति कृत्वा किं वक्तव्यं, के प्रश्नाः, किं प्रष्टव्यम् इत्यादि विषये वयं सर्वे अपि अस्पष्टताम् अनुभवामः। यदि नियमितरूपेण मेलनं भवति तर्हि तत्रापि शनैः शनैः स्पष्टता भवति। तदनन्तरम् ओहो, अस्माकं कार्यम् एतावत् विशालम् अस्ति, अत्र बहु कर्तुम् अस्ति, तर्हि तत्र एषः अंशः अस्मिन् मेलने, द्वितीयः अंशः द्वितीयमेलने, तृतीयः अंशः तृतीयमेलने, एवं एकस्य मेलनस्य मुख्यः विषयः एषः। एवं निर्धार्य यदि वयं नियमितरूपेण मेलनानि अपि कुर्मः तर्हि यथा अस्माभिः अग्रे किं कर्तव्यं, कथं कर्तव्यं, प्रश्नानां समस्यानां समाधानं कथं प्राप्तव्यम्, एषः विषयः चर्चितो भवति, तथैव अस्माकम् अनुभवकथनमपि भवति। गतसप्ताहे अहं मम जनपदे वा मम नगरे वा प्रचारकरूपेण एकस्मिन् गणे गतवान्, तत्र एवं चर्चा आसीत्, तत्र मम अनुभवः ईदृशः। एवं यदा वयं सर्वे परस्परं स्वानुभवान् सर्वेषां सम्मुखम् उपस्थापयामः, एकस्य अनुभवस्य लाभेन अन्येषां क्लेशाः दूरीभवन्ति। एवं परस्पर बलं वर्धते। अतः पुनः कदा अस्माकं समावेशः वयं करिष्यामः इति निर्णयं कृत्वा अद्यतनसमावेशस्य बहु उत्तमरीत्या सर्वं कार्यं सम्पन्नम् इति सर्वेभ्यः एकवारं पुनः
धन्यवादान् त्वा विरमामि। जयतु भारतं, जयतु संस्कृतम्। अस्तु महोदय। अस्तु, धन्यवादः महोदय। अस्तु, अद्यतनकार्यक्रमस्य समापनं कुर्मः। शान्तिमन्त्रं पठित्वा समापनं कुर्मः। आगच्छन्तु। कोऽपि शान्तिमन्त्रं पठितुं शक्नोति वा? अहं पठामि। आम्, पठतु महोदय। ॐ सर्वे भवन्तु सुखिनः, ॐ सर्वे सन्तु निरामया। सुखिनः। अच्छा, वदतु महोदय किञ्चित्। आम्, एकमेकं कृत्वा एकमेकं वाक्यं वदन्तु। वयं सर्वे अपि वदामः महोदय, अनुवदामः। वदन्तु, पुनः वदन्तु। शान्तिमन्त्रः। सर्वे भवन्तु सुखिनः, ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे सर्वे सन्तु सन्तु निरामयाः, निरामयाः, सर्वे भद्राणि पश्यन्तु, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। ॐ शान्ति शान्ति शान्तिः। अस्तु, शुभरात्रिः। धन्यवादः। धन्यवादः। धन्यवादः।